इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। समस्ते देशे लोकसभा निर्वाचनस्य द्वितीयचरणस्य प्रचाराभियानं जवीयस्या गत्या प्रवर्ततेतराम्। नेतारः जनान् स्वपक्षे लोभयितुं जनसभाः सन्ति सम्बोधयन्तः। उच्चशिक्षायां QS इति वैश्विकमानाङ्कने भारतस्य प्रदर्शनम् उत्साहवर्धकम् इति ब्रूते प्रधानमन्त्री श्री नरेन्द्रमोदी। नागरिकोड्डयन महानिदेशालयेन विमानसेवाविभागः समादिष्टः यत् एकस्यामेव PNR इति संख्यायां यात्रारताः न्यूनायुवर्गीयाः बालाः निजमातृपितृभ्यां सह यात्रां कर्तुं निश्चप्रचम् अनुमताः भवेयुः। केन्द्रशासिते जम्मूकश्मीरे सर्वकारेण सर्वेभ्यः अधिकारिभ्यः कर्मकरेभ्यः च डिजिटल इति अङ्कीय हस्ताक्षर प्रमाणपत्रस्य उपयोगः अनिवारीकृतः। यूरोपीय देशानां संघेन वीजा इति पारगमनानुमतिपत्रविषयम् अभिलक्ष्य नूतनाः नियमाः सन्ति प्रख्यापिताः। अपि च IPL इति क्रिकेट प्रतिस्पर्धा मालिकायाम् अद्य चेन्नई सुपर किंग्स दलस्य लखनऊ सुपर जायंट्स दलस्य च मध्ये भविष्यति संघट्टः। अथ वार्ताः विस्तरेण। लोकसभा निर्वाचनस्य द्वितीयचरणार्थं प्रसार अभियानं द्रुतगत्या प्रवर्ततेतराम्। मतदातॄन् प्रभावयितुम् आक्रष्टुं लोभयितुं च विविध राजनैतिकदलानां शीर्षनेतारः सम्पूर्णे देशे नैकाः जनसभाः सम्बोधयन्तः वर्तन्ते। अस्मै चरणाय मतदानं 13 राज्येषु केन्द्रशासितप्रदेशेष्वपि भविष्यति। भारतीय जनता पार्टी दलस्य वरिष्ठनेता केन्द्रीय मन्त्री च अमितशाह कांग्रेस नेतुः P चिदम्बरम् इत्येतस्य तद् वक्तव्यस्य कट्वालोचनां कृतवान्, यस्मिन् सः उक्तवान् आसीत् यत् यदि इण्डी इति संयुतिदलं शासनारूढं भविष्यति तर्हि CAA इत्यस्य निरसनं भविष्यति। एकेन वार्ताभिकरणेन सह वार्तां कुर्वन् श्री शाह प्रख्यापितवान् यत् कांग्रेस दलेन निर्वाचनविजयाय तुष्टीकरणस्य राजनीतिः शस्त्रत्वेन उपयुक्तास्ति। असौ आश्वासितवान् यत् NDA इति प्रशासनं सर्वेषां न्यायार्थं प्रतिबद्धमस्ति। अपि च CAA इति अधिनियमः कदापि निरस्तीकृतो नैव भविष्यति। प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना उच्चशिक्षायां QS इति वैश्विकमानाङ्कने भारतस्य प्रदर्शनम् उत्साहवर्धकं कथितम्। एकस्मिन् सामाजिकसञ्चारपटले श्रीमोदिना निगदितं यत् आगामि भविष्ये गुणवत्तयुतायै शिक्षायै ध्यानप्रदानेन भारतस्य युवशक्तिः लाभान्विता भविष्यति। असौ अग्रे कथितवान् यत् प्रशासनं बृहत्तमे चरणे अनुसन्धान अधिगम नवाचारेभ्यः अधिकं ध्यानं प्रददाति। एतदनन्तरं प्रधानमन्त्री QS इत्येतस्य मुख्य कार्यकारी अधिकारिणा गुञ्जियो क्वेरेली इत्यनेन सह मेलनमन्त्रणां कृतवान्। श्री क्वेरेली वर्यः उद्घोषितवान् यत् आगामिषु केषुचित् सप्ताहेषु QS इति भारतीयोच्च शिक्षा व्यवस्थया सह विषयगत अन्ताराष्ट्रिय विश्वविद्यालयस्य नवीनतम मानाङ्कनस्य परिणामान् विनिमयीकरिष्यति। असौ प्रख्यापितवान् यत् सर्वेषु G20 राष्ट्रेषु अस्मिन् वर्षे भारतीय विश्वविद्यालयैः सुयोच्च प्रदर्शनेषु श्रेष्ठानि परिवर्तनानि नामाङ्कितानि स्वपक्षे कृतानि च। प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना अद्य हनुमान् जन्मजयन्त्याः पावने अवसरे सर्वेभ्यः देशवासिभ्यो जनेभ्यः शुभकामनाः प्रकटिताः सन्ति। सामाजिके सञ्जाले प्रेषिते सन्देशे श्रीमोदी भगवन्तं पवनपुत्रं हनुमन्तं स्मरन् प्रोदैरयत् यत् समस्तस्य देशस्य मदीयपरिवारजनेभ्यः हनुमान् जन्मजयन्त्याः असीम शुभकामनाः सन्तु। पवनपुत्रस्य समर्पणभावः समस्त रामभक्तानां कृते सदैव प्रेरणाशक्तिः भविष्यति। तस्य कृपया विकसित भारतस्य सङ्कल्पः अपि नवोर्जायुक्तः भवेत् इत्येव मे कामना अस्ति। जयतु बजरंग बली।
नागरिकोड्डयन महानिदेशालयेन विमानसेवा विभागः इदं सुनिश्चेतुं समादिष्टः यत् एकस्याम् एव PNR इति संख्यायां यात्रारताः 12 वर्षात् न्यूनायुवर्गीयाः बालाः स्वकीय मातृपितृभ्याम् अभिभावकैश्च सह निर्दिष्टासने यात्रां कर्तुम् अनुमताः भवेयुः। निदेशालयानुसारि वैमानिकयात्रासमये अनेकानि एतादृशानि प्रकरणानि सम्मुखम् आगतानि येषु 12 वर्षात् अल्पायुवर्गीयबालाः PNR इति संख्या भिन्नत्वात् स्वीय मातृपितृ अभिभावकैश्च सह एकस्मिन्नेव आसने उपवेष्टुं समर्थाः नैव जाताः आसन्। निदेशालयेन इदमपि प्रख्यापितं यत् प्रवर्तमान विमानयात्रा परिपत्रम् अनेनैव कारणेन संशोधितं जातम्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि श्रुतिगम्यो भविष्यति। केन्द्रशासिते प्रदेशे जम्मूकश्मीरे सर्वकारेण सर्वेभ्यः अधिकारिभ्यः कर्मकरेभ्यः च डिजिटल इति अङ्कीय हस्ताक्षरीय प्रमाणपत्रस्य उपयोगः अनिवारीकृतः अस्ति। एतत् सर्वं केन्द्रसर्वकारस्य कार्मिकलोकपरिदेवना निवृत्तनिभृतिमन्त्रालयस्य प्राशासनिकपरिष्कारलोकपरिदेवना विभागेन कार्यालयस्य कार्यान्वयनस्य स्थितेः समीक्षायां विनिर्धारितमस्ति। जम्मूकश्मीरे समावेशिता पूर्णं जनसहभागितायुक्तं च निर्वाचनं कारयितुं ह्यः साम्बा जनपदस्य 3 निर्वाचनक्षेत्रेषु रामगढ़े साम्बायां रामगढ़े च वरिष्ठनागरिकेभ्यः असक्तेभ्यः दिव्यांगजनेभ्यश्च गृहतः एव मतदानम् आयोजितम्। AVSC इति सौविध्यान्तर्गतं 14,500मितेभ्यः मतदातृभ्यः गृहेषु एव मतदानस्य सुविधा प्रदानार्थं सौविध्यदलानां घटनं कृतमासीत्। तत्र जनपदे 85 वर्षतः अधिकवयोमितैः जनैः विकलाङ्गदिव्याङ्गजनैः च सहितेषु 14,500मितेषु मतदातृषु 98,400 मतदातृभिः गृहतः मतदानस्य प्रथमे दिने एव AV इति वैकल्पिकगृहमतदानस्य सुविधायाः माध्यमेन निजमताधिकारस्य प्रयोगः कृतः। एतेन पदक्षेपेण समावेशितां सुलभनैर्वाचनिकप्रक्रियां च सुनिश्चयनपूर्वकं जनानां लोकतान्त्रिकसहभागिता संवर्धनस्य दिशायाम् एतद् कार्यं महत्त्वपूर्णां प्रगतिम् इति रूपेण चिह्नीकृतमस्ति। यूरोपीयदेशानां संघेन वीजा इति पारगमनानुमतिपत्रविषयम् अभिलक्ष्य नूतनाः नियमाः प्रख्यापिताः सन्ति, येन भारताद् वारं वारं तत्र यात्राकर्तारः जनाः सुदीर्घ अवधिपूर्वकं बहुप्रवेशपारगमनानुमतिपत्रकाय अपि आवेदनं कर्तुम् अर्हिष्यन्ति। अनेन निर्णयेन यूरोपस्य 39 देशानां यात्रा अतिशय सरला भविष्यति। एतद्विषये यूरोपीय संघस्य प्रतिनिधिमण्डलेन ह्यः नूतनाः नियमाः घोषिताः सन्ति। अनया घोषणया भारताद् यूरोपस्य नियमितयात्राणां कृते नूतननियमस्य व्यवस्थायाम् अन्तर्गतं वीजा इति पारगमनानुमतिपत्रकस्य प्राप्तिः सरला भविष्यति। प्रतिनिधिमण्डलेन प्रोक्तं यत् विगतवर्षत्रये वारद्वयं वीजा प्राप्तेः अनन्तरं वैधरीत्या तस्य उपयोगानन्तरं भारतीयनागरिकेभ्यः अतोपि वर्षद्वयस्य दीर्घकालिक बहुप्रवेशानुमतिपत्रकं प्रदास्यते। अनेन भारतीययात्रिणः लाभान्विताः भविष्यन्ति। IPL इति इंडियन प्रीमियर लीग इत्याख्यायां क्रिकेट प्रतिस्पर्धा मालिकायाम् अद्य चेन्नई नगरस्य MA चिदम्बरम क्रीडाङ्गणे चेन्नई सुपर किंग्स दलस्य लखनऊ सुपर जायंट्स दलस्य च मध्ये स्पर्धा भविष्यति। यस्याः प्रतिस्पर्धायाः प्रसारणं सायंकाले 7:30 समारप्स्यते। ह्यः गतस्पर्धायां जयपुरस्य सवाई मानसिंह क्रीडाङ्गणे राजस्थान रॉयल्स दलेन मुम्बई इंडियंस दलं पराजितम्। इति वार्ताः।